कुचेलनामा भवदः सतीत्यता गतः स सान्दीपनिमन्दिरे द्विजः त्वदेकरागेण धनादिनिस्पृहो दिनानि निन्ये प्रशमे गृहाश्रमे समानशीलापि तदीयवल्लभा तदैव नोचित्तजयं समेयुषि कदाचिदूचे पदवृत्तिलब्धये रमापतिः किं न सखा निषेव्यते इतीरितोऽयं प्रियया क्षुधार्तया जुगुप्समानोऽपि धने मदावहे तदा त्वदालोकनकौतुकाद्ययौ वहन्पटान्ते पृथुकानपायनम् गतोऽयमाश्चर्यमयीं भवत्पुरीं गृहेषु सव्या भवनं समेयिवान् प्रविश्य वैकुण्ठमिवापनिर्वृतिं तवादिसम्भावनया तु किं पुनः प्रभूजितं तं प्रियया च वेजितं करे गृहीत्वा कथय पुरा कृतं यदिन्दनार्थं गुरुदारचोदितैः अपर्तुवर्षं तदमर्षिकानने त्रबाजुषोऽस्मात् पृथुकं बलादत प्रगृह्य मुष्टौ सकृदाशिते त्वया कृतं नन्वियतेति सम्भ्रमाद् रमा किलोपेत्यकरं रुरोदते भक्तेषु भक्तेन समानितस्त्वया पुरीं वसन्येकनिशां महासुखं बदापरेद्युद्रविनं विनाययौ विचित्ररूपस्तव कल्वनुग्रहः यदि ह्यया शिष्यमदास्यदच्युतो वदामि भार्या किमिति व्रजन्नसौ त्वदुक्तिलीलास्मितमग्नति पुनः क्रमादपश्यन्मणिदिप्रमालयं किं मार्गविभ्रंश इति प्रमंशनं गृहं प्रविष्टः सददर्शवल्लभां सखीपरीतां मणिहेमभूषितां बुबोध च त्वत्करुणां महाद्भुतां सरत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्तिभरोमृतं ययौ त्वमेव मापूरितभक्तवाञ्छितो मरुत्पुराधीश हरस्व मे गदान् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।